नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पितमातृता मुखमृषा द्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। अद्वैतसिद्धौ प्रथमे परिच्छेदे ज्ञाननिवर्त्यत्वान्यथानुपपत्तिः इति प्रकरणम् अस्माभिः पठ्यमानमस्ति। मिथ्यात्वे अनुमानप्रमाणं श्रुतिप्रमाणञ्च उपन्यस्य अर्थापत्तिप्रमाणोपन्यासार्थम् इदं प्रकरणं वर्तते। तरतिशोकमात्मवित् विद्वान्नामरूपाद्विमुक्तः इत्यादिभिः श्रुतिभिः प्रपञ्चस्य ज्ञाननिवर्त्यत्वम् उपपादितम्। ज्ञाननिवर्त्यत्वं प्रपञ्चे तदैव भवितुम् अर्हति यदि प्रपञ्चः अज्ञानकल्पितः मिथ्या स्यात्। तर्हि श्रुत्युक्तस्य ज्ञाननिवर्त्यत्वस्य उपपादनाय अज्ञानकल्पितत्वरूपं मिथ्यात्वं प्रपञ्चस्य कल्प्यते इति अस्माकं प्रक्रिया। अत्र अवधेयः अंशः अयं यत् ज्ञाननिवर्त्यत्वमात्रं मिथ्यात्वप्रयोजकं न। ज्ञानेन यस्य निवृत्तिर्भवति तत्सर्वं मिथ्या इति अस्माकम् आशयो नास्ति। यत्र अधिष्ठानप्रमात्वं निवर्तकतावच्छेदकं तत्रैव निवर्त्यस्य मिथ्यात्वं। यत्र ज्ञानस्य अधिष्ठानप्रमात्वेन रूपेण निवर्तकत्वं तत्रैव निवर्त्यस्य मिथ्यात्वम् इति अस्माकं सिद्धान्तो वर्तते। निवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं निवर्त्यतावच्छेदकं मिथ्यात्वं। तथा च अयं नियमः सिद्धो वर्तते न कल्पनीयः इत्येतत् गतकक्षायाम् अस्माभिः दृष्टमासीत्। शुक्तिरूप्यस्थलम् उदाहृत्य अयं नियमः व्युत्पादयितुं शक्यते इति ह्यः अन्ततो गत्वा अस्माभिः दृष्टम्। शुक्तिज्ञानस्य येन रूपेण निवर्तकत्वं तेनैव रूपेण आत्मज्ञानस्यापि निवर्तकत्वम्। शुक्तिज्ञानस्य केन रूपेण निवर्तकत्वम्? अधिष्ठानप्रमात्वेन रूपेण निवर्तकत्वम्। तर्हि आत्मज्ञानस्यापि अधिष्ठानप्रमात्वेन रूपेण निवर्तकत्वम्। एवमेव शुक्तिरूप्यस्य रजतस्य सर्पस्य येन रूपेण निवर्त्यत्वं तेनैव रूपेण जगतः अपि निवर्त्यत्वम्। रूप्यस्य मिथ्यात्वात् निवर्त्यत्वं तद्वत् प्रपञ्चस्यापि मिथ्यात्वादेव ब्रह्मसाक्षात्कारनिवर्त्यत्वं वर्तते इत्येतत् गतकक्षायाम् अस्माभिः विस्तरेण दृष्टं वर्तते। एतदुपरि न्यायामृतकाराणां केचन प्रश्नाः सन्ति। अद्य अत्यन्तं सरलः विचारः वर्तते। किम् उक्तं वेदान्तिना?
यत्र ज्ञानस्य अधिष्ठान प्रमात्वेन रूपेण निवर्तकत्वं तत्रैव निवर्त्यस्य मिथ्यात्वम् इति उक्तम्। इदं सम्यक्, किन्तु श्रुतिः किं वदति इति सम्यक् ज्ञातव्यम्। का श्रुतिः अस्माभिः आलोचिता? तरति शोकमात्मवित्। अनया श्रुत्या किम् उक्तं? प्रपञ्चस्य ज्ञाननिवर्त्यत्वम् उक्तम्। ज्ञानपदेन अत्र ब्रह्मसाक्षात्कारः एव विवक्षितः अस्ति। ब्रह्मज्ञाननिवर्त्यत्वं प्रपञ्चस्य उक्तम्। ब्रह्मज्ञाने निवर्तकता वर्तते, प्रपञ्चे निवर्त्यता वर्तते। श्रुत्या किमुक्तं? ब्रह्मज्ञाननिवर्त्यत्वं प्रपञ्चस्य उक्तम्। ज्ञाननिष्ठनिवर्तकतावच्छेदकं किम् इति श्रुत्या उक्तं वा? श्रुत्या निवर्तकतावच्छेदकं किम् इति नैव उक्तमस्ति। श्रुत्या एतावदेव उक्तं, ब्रह्मज्ञानेन प्रपञ्चो निवर्तते। ब्रह्मज्ञानस्य केन रूपेण निवर्तकता इति श्रुत्या उक्तं वा? तर्हि कथम् अद्वैतिना अकस्मादुच्यते अधिष्ठानप्रमात्वेन रूपेण ब्रह्मज्ञानस्य निवर्तकता? इममंशं श्रुतिः न बोधयति। श्रुतिस्तत्र उदासीना। श्रुत्या तु किमुक्तं? ब्रह्मज्ञाननिवर्त्यः प्रपञ्चः। एतावदेव श्रुत्या उक्तमस्ति। ब्रह्मज्ञानस्य केन रूपेण निवर्तकत्वम् इति श्रुत्या नैव उक्तम्। किञ्च अद्वैती इदमपि उक्तवान्, यत्र अधिष्ठानप्रमात्वेन निवर्तकत्वं तत्रैव निवर्त्यस्य मिथ्यात्वम्। अत्र अधिष्ठानप्रमात्वेन ब्रह्मज्ञानस्य निवर्तकत्वम् अस्ति वा न वा इत्यत्र किं मानम्? श्रुतिर्मानमिति न वक्तव्यम्। श्रुत्या निवर्तकतावच्छेदकं रूपं नैव प्रतिपादितम् अस्ति। सम्यक्। तर्हि द्वैतिनः प्रतिपक्षिणः इदम् अङ्गीकुर्वन्ति, यत्र अधिष्ठानप्रमात्वेन ज्ञानस्य निवर्तकत्वं तत्रैव निवर्त्यस्य मिथ्यात्वम्। अयमंशः तैरङ्गीक्रियते चेदपि प्रकृते आत्मज्ञानस्य प्रपञ्चनिवर्तकत्वं श्रुत्या उक्तम्। केन रूपेण निवर्तकत्वम्? अन्येन रूपेण निवर्तकत्वं स्यात्। अधिष्ठानप्रमात्वेन आत्मज्ञानस्य निवर्तकत्वम् अस्ति चेदेव प्रपञ्चे मिथ्यात्वम् आयाति। एतद् बोधयितुं तस्य प्रश्नः वर्तते। बहूनां स्थलानां निर्देशं कृत्वा ज्ञाननिवर्त्यत्वं यत्र वर्तते, किन्तु ज्ञाननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं नास्ति, तादृशानि बहूनि स्थलानि पूर्वपक्षिणा प्रदर्श्यन्ते। निवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं नास्ति, तादृशं बहु स्थलं प्रदर्श्यते। तत्स्थलप्रदर्शनेन अस्माभिः किं ज्ञातव्यमित्युक्ते, सत्यस्यापि ज्ञानेन निवृत्तिः भवितुम् अर्हति। ज्ञानेन निवृत्तिर्भवति इत्येतावता निवर्त्यस्य मिथ्यात्वं नैव स्वीकर्तव्यमस्ति। शास्त्रप्रामाण्यम् अस्ति इति कृत्वा सत्यस्यापि ज्ञाननिवर्त्यत्वं भवितुम् अर्हति। अहं कानिचित् उदाहरणानि आदौ एव निरूपयामि, पश्चात् पङ्क्तिसमन्वयावसरे तानि उदाहरणानि पुनरपि आलोचयितुं शक्यन्ते। एकम् उदाहरणम् अस्माभिः तृतीयमिथ्यात्वे दृष्टम् अस्ति। उत्तरज्ञाननिवर्त्यत्वं पूर्वज्ञाने वर्तते। उत्तरज्ञानेन पूर्वज्ञानं निवर्तते। उत्तरज्ञानं निवर्तकं, पूर्वज्ञानं निवर्त्यं। पूर्वज्ञाने उत्तरज्ञाननिवर्त्यत्वम् अस्ति, किन्तु उत्तरज्ञाननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं न, किन्तु उत्तरविरोधिगुणत्वम्। योग्यविभुविशेषगुणानां स्वोत्तरवर्तिगुणनाश्यत्वम् इति नियमानुरोधेन
उत्तरज्ञानं पूर्वज्ञानस्य निवर्तकं भवति। निवर्तकतावच्छेदकं किम्? अधिष्ठानप्रमात्वं न उत्तरगुणत्वं। यतः उत्तरज्ञानम् उत्तरविरोधिगुणत्ववत् अतएव पूर्वज्ञानस्य निवर्तकम्। अतएव तादृशस्थले पूर्वज्ञानं मिथ्या इति व्यवहारो नास्ति। यद्यपि उत्तरज्ञाननिवर्त्यत्वं पूर्वज्ञाने आयाति, तथापि पूर्वज्ञानं मिथ्या इति न उच्यते। कुतः? ज्ञाननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं न। एवं एवं सकलस्य प्रपञ्चस्य अधिष्ठानम् आत्मा इति कदा वक्तुं शक्यते? प्रपञ्चस्य मिथ्यात्वसिद्ध्यनन्तरम् इदं वक्तुं शक्यते यत् प्रपञ्चः आत्मनि आरोपितो वर्तते। आत्मा एव प्रपञ्च अध्यासस्य अधिष्ठानम्। मिथ्यात्वसिद्धेः प्राक् इदं वक्तुं शक्यते वा? न शक्यते इति आशयः। यदा द्वैतिभिः सह जल्पकथा प्रचलति तदानीं पूर्वमेव अस्माभिः निश्चित्य आत्मा एव सकलजगदधिष्ठानम् इति पूर्वमेव निश्चयं कृत्वा तान् प्रति बोधयितुं वयं न शक्नुमः इति मम भाति। यदा प्रपञ्चमिथ्यात्वं दृश्यत्वादि हेतुना वा श्रुत्या वा एतादृश अर्थापत्तिप्रमाणेन वा सिद्ध्यति, ततः परम् आत्मनः प्रपञ्च अधिष्ठानत्वं सिद्ध्यति। तावत्पर्यन्तं सः अंशः सन्दिग्धः इति स्वीकर्तव्यम्। स्वकीयगोष्ठ्याम् अयमंशः स्फुटतया वक्तुं शक्यते, किन्तु प्रतिपक्षिणां कृते यदि वक्तव्यम् आत्मा एव प्रपञ्चस्य अधिष्ठानं, तर्हि प्रपञ्चः आत्मनि आरोपितः इति सिद्धं भवेत्। तद् एतावता न सिद्धम् इति कृत्वा श्रुत्या अधिष्ठानप्रमात्वेन रूपेण आत्मज्ञानस्य निवर्तकता उक्ता इति न वक्तुं शक्यते। तत्र प्रकारान्तरम् अन्वेषणीयम् इति मम भाति। एवं भवतां प्रश्नस्य संक्षेपेण अनुवादं कृत्वा उत्तरं वदामि। तृतीयमिथ्यात्वे एव इदम् उक्तम् अस्ति यत् ज्ञाननिवर्त्यत्वं कीदृशं विवक्षितम्? ज्ञानप्रयुक्त अवस्थितिसामान्यविरह प्रतियोगित्वरूपं ज्ञाननिवर्त्यत्वं विवक्षितम् इति तत्रैव समाधानम् उक्तं। पुनरपि एतादृशः प्रश्नः अस्मिन् सन्दर्भे किमर्थं क्रियते इति भवतां प्रश्नः। उत्तरम् अत्यन्तं सरलम् अस्ति। पश्यन्तु, न्यायामृतग्रन्थः केनचित् क्रमेण प्रवृत्तः वर्तते। सिद्धिग्रन्थः तेनैव क्रमेण प्रवर्तते। येन क्रमेण न्यायामृतकारैः अद्वैतसिद्धान्तानां सङ्कलनं कृत्वा तत्र दोषाभिधानं कृत्वा आक्षेपाः प्रदर्शिताः, तेनैव क्रमेण सिद्धिकाराः उत्तरं वदन्तः सन्ति। इदानीं तृतीये मिथ्यात्वेपि न्यायामृतकारैः एतादृशः आक्षेपः कृतः स्यात्। तस्य समाधानं सिद्धिकारैर्दृष्टम् उक्तं, किन्तु सिद्धौ यत् समाधानम् उक्तं तत् न्यायामृतकारैः न पठितमस्ति। न्यायामृतग्रन्थः प्राक् खलु? तर्हि तत्र अयं प्रश्नः पुनरपि कृतः अस्ति। इदं भवन्तः तत्र तत्र अवलोकयितुम् अर्हन्ति। पुनः पुनः ते एव प्रश्नाः आयान्ति। तत्र किं कारणम् इत्युक्ते अस्मदाचार्याः वदन्ति यत् यद्यपि भवन्तः अस्य प्रश्नस्य इदमुत्तरं सिद्धिकारैरुक्तम् इति जानन्ति, किन्तु यैः न्यायामृतं प्रणीतं तेषां किं कार्यमासीत्? क्रमेण दोषाः प्रदर्शिताः, क्रमेण आक्षेपाः कृताः। अस्माभिः उत्तरं दत्तम् अस्ति इति वयं जानीमः,
तैस्तु तृतीयमिथ्यात्वेऽपि स एव आक्षेपः कृतः, अस्मिन् प्रकरणेऽपि स एव आक्षेपः कृतः। तैः उत्तरं न दृष्टमस्ति। सम्यक् अवगम्यते वा? अवगतं खलु? तैः प्रश्नानाम् आवलिः प्रदत्ता वर्तते। अस्माभिः एकवारम् उत्तरं दत्तं, द्वितीयवारं स एव प्रश्नः आगच्छति चेत् वयं पृच्छामः, इदं तु पूर्वमेव उपपादितं किल, पुनरपि अत्र कुतः इत्युक्ते ग्रन्थे, न्यायामृतग्रन्थे येन क्रमेण प्रश्नाः सन्ति तेन क्रमेण सिद्धिकारैः उत्तरम् उच्यते इति आशयः अस्ति। प्रकृतमनुसरामः। एकम् उदाहरणं मया उक्तं, यत्र ज्ञाननिवर्त्यत्वमस्ति, मिथ्यात्वं नास्ति। कुतः मिथ्यात्वं नास्ति? तत्र ज्ञाननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं न, किन्तु उत्तरविरोधिगुणत्वम्। द्वितीयम् उदाहरणं वदामि। भवन्तः एवं न चिन्तयन्तु अहं पङ्क्तिं न पठामि इति। सर्वाणि उदाहरणानि उक्त्वा अनन्तरं पङ्क्तिं पठामः, तदानीं स्फुटं पङ्क्तिसमन्वयो भविष्यति। द्वितीयम् उदाहरणम् अपि ह्यः मया प्रदर्शितम् आसीत्। सेतुं दृष्ट्वा समुद्रस्य ब्रह्महत्यां व्यपोहति इति स्मृतिः वर्तते। सेतुदर्शनेन पापं निवर्तते इति तस्य आशयः। सेतुदर्शनमित्युक्ते किञ्चित् ज्ञानमेव, सेतुविषयकं प्रत्यक्षज्ञानं सेतुदर्शनं। तेन दर्शनेन पापं निवर्तते। तर्हि पापे सेतुदर्शनरूपज्ञाननिवर्त्यत्वम् अस्ति, किन्तु पापस्य मिथ्यात्वं केनापि उच्यते वा? न उच्यते। कुतः न उच्यते? सेतुदर्शनं निवर्तकं, किन्तु सेतुदर्शननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं न। सेतुदर्शनेन पापं निवर्तते। कुतः? सेतुदर्शनं विहितम् इति कृत्वा। विहितक्रियात्वं सेतुदर्शने वर्तते, अतः सेतुदर्शनेन पापस्य निवृत्तिर्भवति। सेतुदर्शनम् अधिष्ठानप्रमा इति कृत्वा पापस्य निवृत्तिर्न भवति। सेतुदर्शनेन पापं निवर्तते, सेतुदर्शने निवर्तकता वर्तते, किन्तु निवर्तकतावच्छेदकं किम्? विहितक्रियात्वम्। यतः स्मृत्या विहितं प्रायश्चित्तरूपेण, अतः सेतुदर्शनेन पापं निवर्तते। सेतुः जलविधारणः, जलविधारणार्थं यत् निर्मितम् अस्ति। अत्र एकः संशयः भवितुम् अर्हति, अतः आदौ तस्य स्पष्टीकरणं करोमि। द्युब्भाद्यायतनं स्वशब्दात् इति शारीरकमीमांसाशास्त्रे प्रथमे अध्याये तृतीये पादे प्रथमम् अधिकरणम्। तत्र सेतुशब्दस्य कोऽर्थः इति चिन्तितम् अस्ति। सामान्यतः अस्मिन् काले सेतुः इत्यस्य ब्रिड्ज् इति ट्रान्स्लेशन् क्रियते, किन्तु संस्कृतभाषायां सेतुः इति पदं शीङ् बन्धने इति धातुना निष्पन्नं वर्तते। तस्य वस्तुतः अर्थः वर्तते डैम्, न तु ब्रिड्ज्। जलस्य विधारणार्थं यत् निर्मीयते तत् सेतुशब्देन व्यपदिश्यते। सम्यक्। तर्हि सेतुं दृष्ट्वा इत्युक्ते रामेश्वरस्य सेतुं दृष्ट्वा इति अर्थः स्यात्। यत्किञ्चित् सेतुं दृष्ट्वा ब्रह्महत्यां न व्यपोहति, एतद्विषये सिद्धान्तकथनावसरे विस्तरेण निरूपणम् अस्ति। सम्यक् वा? सेतुदर्शनेन पापं निवर्तते। अत्यन्तं सुलभः उपायः उक्तः खलु इति न। इदं कीदृशं स्थलमित्युक्ते गङ्गास्नानेन पापं निवर्तते। गङ्गास्नानेन पापं निवर्तते इति श्रुतं खलु। तर्हि गङ्गातीरवासिनां प्रतिदिनं तत्रैव ये स्नानं कुर्वन्ति तेषां पापमेव न स्यात्। गङ्गास्नानेन पापं निवर्तते इत्युक्ते गङ्गास्नानमात्रेण पापं न निवर्तते। तत्र बहवः क्रियाकलापाः अङ्गत्वेन सन्ति। तादृश अङ्गकलापविशिष्टगङ्गास्नानस्यैव पापनिवर्तकत्वं वर्तते। तद्वदेव सेतुदर्शनमात्रेण पापं निवर्तते चेत् तत्रत्यं म्लेच्छानां पापमेव न स्यात्। तैः प्रतिदिनं सेतुः दृश्यते। अतः विहितक्रियाकलापविशिष्टसेतुदर्शनस्यैव तत्र पापनिवर्तकत्वम् इति अग्रे सिद्धान्तनिरूपणावसरे आचार्याः स्वयमेव वक्ष्यन्ति।
इदं द्वितीयमुदाहरणं यत्र ज्ञाननिवर्त्यत्वम् अस्ति पापे किन्तु पापस्य मिथ्यात्वं नास्ति। कुतः? सेतुदर्शननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं न, किन्तु अन्यत् किमपि विहितक्रियात्वम् इति। अन्यदेकमुदाहरणमस्ति। संस्कारेण, क्षम्यतां, स्मरणेन संस्कारो निवर्तते। स्मरणेन संस्कारो निवर्तते। इदमपि भवन्तः पुनः वदेयुः, तृतीयमिथ्यात्वस्य समाधानमुक्तं किल। समाधानमुक्तं, किन्तु न्यायामृतकारैः समाधानं न श्रुतं खलु, अतः तैः पुनः प्रश्नः कर्तुं शक्यते। स्मरणेन संस्कारः नश्यति। स्मरणमिति ज्ञानं, तर्हि ज्ञाननिवर्त्यत्वं संस्कारे अस्ति, किन्तु स्मरणनिष्ठनिवर्तकतावच्छेदकं किं? फलत्वं। फलनाश्य संस्कारः इति नियमः वर्तते। संस्कारस्य फलं स्मृतिः, स्मृतिः संस्कारं निवर्तयति। केन रूपेण? फलत्वेन रूपेण, अधिष्ठानप्रमात्वेन रूपेण स्मृतेः संस्कारनिवर्तकत्वं नास्ति इति एकं स्थलम्। अन्यत् किं स्थलम्? अत्र लिखितमस्ति रागादिकं प्रति विषयदोषदर्शनत्वेन इति अस्ति। कस्मिंश्चित् वस्तुनि मम रागो वर्तते, यदि अहं तस्मिन् विषये दोषं पश्यामि तर्हि रागो निवर्तते। सम्यक्? कस्मिंश्चित् वस्तुनि मम रागो वर्तते, यदि अहं तस्मिन् वस्तुनि दोषं पश्यामि अथवा कश्चित् मां बोधयति तत्र सः दोषो वर्तते इति, तर्हि दोषं यदा पश्यामि, दोषदर्शनं मम जातं चेत् रागो निवर्तते। दोषदर्शनं रागनिवर्तकं। सम्यक्? तर्हि रागे दोषदर्शननिवर्त्यत्वम् आगतं। रागः दोषदर्शनेन निवर्तते। सम्यक्? तावता रागस्य मिथ्यात्वम् इति उच्यते वा? नास्ति। तर्हि पूर्वपक्षी किं कर्तुम् इच्छति इत्युक्ते बहूनि तादृशस्थलानि वदति यत्र ज्ञाननिवर्त्यत्वम् अस्ति, मिथ्यात्वं तु नास्ति। सम्यक्? इदमेकं स्थलम्। अन्यत् किं स्थलं? विषं प्रति गरुडध्यानत्वेन इति। विषबाधा जाता चेत् गरुडध्यानं कर्तव्यम् इति स्मृतौ विहितं वर्तते। विषं सर्पेण दष्टः कश्चित्, तस्मिन् शरीरे विषस्य सञ्चारो भवति, तद्वशात् कश्चित् क्लेशः अनुभूयते, कदाचित् मरणादिकम् अपि स्यात्। इयमेव विषबाधा इति मया विवक्षिता वर्तते। तर्हि विषबाधा अस्ति चेत् किं क्रियताम्? औषधं तु स्वीकर्तव्यं, किन्तु स्मृतौ उक्तं गरुडध्यानेन विषं निवर्तते इति। गरुडध्यानम् इत्युक्ते ज्ञानमेव। ध्यानमिति ज्ञानविशेषः। सम्यक्? तर्हि इदानीं गरुडध्यानं विषस्य निवर्तकं, विषं गरुडध्याननिवर्त्यम्। विषे निवर्त्यता वर्तते, गरुडध्याने निवर्तकता वर्तते, किन्तु गरुडध्यानेन विषं निवर्तते इत्येतावता विषं मिथ्या इति केनापि उच्यते वा? कुतः? तत्र गरुडध्यानस्य अधिष्ठानप्रमात्वेन रूपेण निवर्तकत्वं नास्ति, किन्तु गरुडध्यानत्वेन विहितक्रियात्वेन वा निवर्तकत्वं। सम्यक्? इदमपि एकं स्थलम्। तथा च एतत् सर्वम् उक्त्वा पूर्वपक्षी किं वक्तुम् इच्छति इत्युक्ते मिथ्यात्वं विनापि ज्ञाननिवर्त्यत्वं भवति खलु। तर्हि ज्ञाननिवर्त्यत्वं श्रुत्या उक्तम् इत्येतावता मिथ्यात्वं कल्पनीयम् इति कुतः? कथम् आरम्भः अस्ति? श्रुत्या ज्ञाननिवर्त्यत्वम् उक्तम्, ज्ञाननिवर्त्यत्वान्यथानुपपत्या मिथ्यात्वं कल्प्यते इति अस्माभिरुच्यते। भोः, सत्यस्यापि ज्ञाननिवर्त्यत्वम् अस्ति खलु एतादृशेषु स्थलेषु। तर्हि भवान् किमर्थम् आग्रहं करोति? ज्ञाननिवर्त्यत्वम् अस्ति, तत् उपपादनीयं चेत् अवश्यं मिथ्यात्वं कल्पनीयम् इति तव आग्रहः कुतः? यदि अहं वदामि अधिष्ठानप्रमात्वेन यत्र ज्ञाननिवर्त्यत्वं तत्र निवर्त्यस्य मिथ्यात्वं, तदानीं पूर्वपक्षी पृच्छति इदं सम्यक्, किन्तु अधिष्ठानप्रमात्वम् एव निवर्तकतावच्छेदकम् इति श्रुत्या नैव उक्तमस्ति। अवगतं वा? तरति शोकमात्मवित् इति श्रुत्या किमुक्तं? प्रपञ्चः आत्मज्ञानेन निवर्तते। ज्ञाननिष्ठनिवर्तकतावच्छेदकं श्रुत्या उक्तं वा?
भवान् पूर्वमेव निश्चित्य स्थापितवान् प्रपञ्चस्य मिथ्यात्वं कथञ्चित् साधनीयम्, अतः भवान् वदति आत्मज्ञानस्य निवर्तकत्वम् अधिष्ठानप्रमात्वेन रूपेण, श्रुत्या तन्न उक्तमस्ति, श्रुतिस्तत्र उदासीना। सम्यक्। तर्हि एवं रूपेण पूर्वपक्षो वर्तते। सम्यक्। इतः परं पङ्क्तिसमन्वयार्थं यत्नं कुर्मः। प्रायः 50% पङ्क्त्यर्थः मया एतावता उक्तः वर्तते। पङ्क्तिं पठित्वा इतः परं पश्यामः। ननु भवेदेतदेवम् इति पूर्वपक्षः आरभ्यते। सम्यक्। भवेदेतदेवम् इत्युक्ते भवता यदुक्तं तद्भवेत्। भवता सिद्धान्तिना अद्वैतिना किमुक्तं? यत्र अधिष्ठानप्रमात्वेन रूपेण ज्ञानस्य निवर्तकता तत्र निवर्त्यस्य मिथ्यात्वम् इति यद् उक्तं तद्भवेत्। सम्यक्। किन्तु श्रुत्या उक्तं वा? श्रुत्या तन्न उक्तम् इति प्रश्नो वर्तते। ननु भवेदेतदेवं यदि आत्मज्ञानस्य प्रपञ्चे निवर्त्ये शुक्त्यादिज्ञानसाधारणम् अधिष्ठानप्रमात्वमेव अवच्छेदकम् इत्यत्र किञ्चित् मानं भवेत्। आत्मज्ञानेन प्रपञ्चो निवर्तते इत्यत्र श्रुतिः मानम्, किन्तु आत्मज्ञानस्य निवर्तकत्वम् अधिष्ठानप्रमात्वेन रूपेण इत्यत्र किं मानम्? नास्ति मानम्। भवदुक्तं सर्वं सम्यक्, किन्तु तत्र मानं किमस्ति इति उच्यताम्। सम्यक्। पङ्क्त्यर्थः अवगतः। यदि आत्मज्ञानस्य प्रपञ्चे निवर्त्ये शुक्त्यादिज्ञानसाधारणम्, शुक्तिज्ञाने यत् अधिष्ठानप्रमात्वं वर्तते तदेव अधिष्ठानप्रमात्वम् आत्मज्ञानेऽपि वर्तते चेत् प्रपञ्चस्य मिथ्यात्वं सिद्ध्येत्। इदं सम्यक्, किन्तु तत्र किं मानम्? यदि आत्मज्ञानस्य प्रपञ्चे निवर्त्ये शुक्त्यादिज्ञानसाधारणम् अधिष्ठानप्रमात्वम् एव अवच्छेदकम् इत्यत्र किञ्चिन्मानं यदि स्यात् तर्हि भवदुक्तं सर्वं समीचीनं स्यात्। रूपान्तरेण किञ्चित् मानं भवेत्। मानं नास्ति इत्याशयः। श्रुत्या तन्न उक्तं। रूपं निवर्तकतावच्छेदकरूपं श्रुत्या न निर्दिष्टमस्ति। सम्यक्। रूपान्तरेणापि निवर्तकत्वसम्भवात्। अधिष्ठानप्रमात्वेन रूपेण एव ज्ञानस्य निवर्तकत्वम् इति कोऽपि नियमो नास्ति। रूपान्तरेणापि निवर्तकत्वं सम्भवति। सम्यक्। गरुडध्यानत्वेन गरुडध्यानस्य विषनिवर्तकत्वम्, विहितक्रियात्वेन रूपेण सेतुदर्शनस्य पापनिवर्तकत्वम्, उत्तरगुणत्वेन उत्तरज्ञानस्य पूर्वज्ञाननिवर्तकत्वं, रूपान्तरेणापि निवर्तकत्वं सम्भवति। रूपान्तरेणापि निवर्तकत्वसम्भवात्। भोः श्रुतिः मानम् इति चेन्न। श्रुतिस्तु द्वैतप्रपञ्चस्य अद्वितीय आत्मज्ञानं निवर्तकम् इत्येतावन्मात्रे प्रमाणं न तु अवच्छेदकविशेषे अपि। सम्यक्। श्रुतिः किं करोति? आत्मज्ञानेन प्रपञ्चो निवर्तते इत्येतावन्मात्रं बोधयति। आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं किम् इति श्रुतिः न बोधयति। सम्यक् समन्वयो जातः। श्रुतिस्तु द्वैतप्रपञ्चस्य अद्वितीय आत्मज्ञानं निवर्तकम् इत्येतावन्मात्रे प्रमाणं न तु अवच्छेदकविशेषे अपि। सम्यक्। तदानीम् अस्माभिः अवान्तरशङ्का एका कर्तुं शक्यते। का शङ्का? वो ज्ञाननिवर्त्यत्वम् अस्ति खलु, तर्हि मिथ्यात्वं स्वीक्रियताम्। ज्ञाननिवर्त्यत्वान्यथानुपपत्या मिथ्यात्वं स्वीक्रियताम् इत्युक्ते तन्न। सेतुदर्शनादिस्थले किम् उच्यते तर्हि इति सः पूर्वपक्षी समाधानं वदिष्यति। सम्यक्। न च ज्ञाननिवर्त्यतामात्रान् मिथ्यात्वसिद्धिः। ज्ञाननिवर्त्यत्वम् अस्ति इत्येतावता मिथ्यात्वसिद्धिः इति न च वाच्यम्। कुतः? सेतुदर्शनादिनिवर्त्य दुरितादिषु व्यभिचारात्। सेतुदर्शनेन दुरितं निवर्तते, किन्तु तस्य मिथ्यात्वं नास्ति। मिथ्यात्वं विनापि तत्र ज्ञाननिवर्त्यत्वम् अस्ति। अतः प्रपञ्चो मिथ्या ज्ञाननिवर्त्यत्वादिति न वक्तव्यम्। मिथ्यात्वं यत्र नास्ति दुरिते तत्रापि हेतुः ज्ञाननिवर्त्यत्वम् अस्ति।
स्पष्टम्? न च ज्ञाननिवर्त्यतामात्रान् मिथ्यात्वसिद्धिः सेतुदर्शनादिनिवर्त्य दुरितादिषु व्यभिचारात्। सम्यक्? तदानीम् एका शङ्का, भोः तत्र विहितक्रियात्वेन ज्ञानस्य निवर्तकत्वम्, अत्र तु अधिष्ठानप्रमात्वेन ज्ञानस्य निवर्तकत्वम् इति अद्वैतिना वक्तुं शक्येत। किन्तु सः पुनः तमेव प्रश्नं करोति, अत्र रूपान्तरम् अवच्छेदकं न इति भवता कथं ज्ञातम्? श्रुत्या न उक्तं खलु? पश्यन्तु, संगतिं स्मरन्तु। सेतुदर्शनेन दुरितं निवर्तते, सेतुदर्शनं निवर्तकं, निवर्तकतावच्छेदकं विहितक्रियात्वम्, अतः तत्र दुरितस्य मिथ्यात्वं नास्ति। किन्तु आत्मज्ञानेन प्रपञ्चो निवर्तते, तत्र आत्मज्ञाने निवर्तकता वर्तते, निवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं भवतु, तर्हि प्रपञ्चस्य मिथ्यात्वं लभ्यते खलु इति यदि अद्वैती वदेत्, तर्हि पूर्वपक्षिणः कथं खण्डनं कुर्वन्ति? भोः रूपान्तरम् अवच्छेदकं न इति भवता कथं ज्ञातं? श्रुत्या तु न बोधितं खलु, तर्हि अकस्मादेव भवता निर्णयः क्रियते, इदं न उचितम् इति आशयेन अग्रिमा पङ्क्तिः वर्तते। तत्र इत्युक्ते सेतुदर्शनादिस्थलेषु तत्र विहितक्रियात्वादिना निवर्तकत्वान् न व्यभिचारः इति चेत् प्रकृतेऽपि रूपान्तरं न अवच्छेदकम् इति कुतो निर्णायि? त्वया कथं निर्णयः कृतः? प्रकृते रूपान्तरम् अवच्छेदकं न, किन्तु अधिष्ठानप्रमात्वमेव अवच्छेदकम् इति त्वया कथं निर्णीतं? कुतो निर्णायि? कस्मात् हेतोः एवं निर्णयः कर्तुं शक्यते? श्रुत्या तु न उक्तं किल? अकस्मात् भवान् निर्णयं करोति? इदं न उचितम्। अवगतम्? पश्यन्तु, इतः परं पट्टिका वर्तते उदाहरणानाम्। ज्ञानस्य हि स्वप्रागभावं प्रति प्रतियोगित्वेन निवर्तकता। इदं मया विस्मृतं कथनावसरे, इदमेव प्रथमम् उदाहरणम् आसीत्। ज्ञानप्रागभावः ज्ञानेन निवर्तते। सम्यक् खलु? ज्ञानप्रागभावः ज्ञानेन निवर्तते, तर्हि ज्ञाननिवर्त्यत्वं ज्ञानप्रागभावे वर्तते। ज्ञानं निवर्तकं, ज्ञानप्रागभावः निवर्त्यः। सम्यक्? ज्ञाननिवर्त्यत्वं ज्ञानप्रागभावे वर्तते। तावता ज्ञानप्रागभावो मिथ्या इत्युच्यते वा? न उच्यते। कुतः? ज्ञानस्य निवर्तकता केन रूपेण? प्रतियोगित्वेन रूपेण। ज्ञानं ज्ञानप्रागभावस्य निवृत्तिं करोति। कुतः? प्रतियोगित्वात्। यतः ज्ञाने प्रतियोगित्वं वर्तते, अतः ज्ञानस्य प्रागभावनिवर्तकत्वं वर्तते। सम्यक्? प्रतियोगित्वेन रूपेण ज्ञाननिवर्त्यत्वं प्रागभावे अस्ति, अतः प्रागभावस्य मिथ्यात्वं नास्ति। स्पष्टं? पश्यन्तु, ज्ञानस्य हि स्वप्रागभावं प्रति प्रतियोगित्वेन निवर्तकता। स्पष्टं? पूर्वज्ञानादिकं प्रति तु उत्तरविरोधिगुणत्वेन निवर्तकता। स्पष्टं? संस्कारं प्रति फलत्वेन निवर्तकता। रागादिकं प्रति विषयदोषदर्शनत्वेन निवर्तकता। स्पष्टमस्ति न वा? कुत्र विषं प्रति गरुडध्यानत्वेन निवर्तकता। सेत्वादिदर्शनस्य दुरितं प्रति विहितक्रियात्वेन निवर्तकता। स्पष्टम्? एवञ्च एतेषु उदाहरणेषु जागरूकेषु भवान् कथम् अकस्मात् वदति प्रपञ्चो मिथ्या इति? सत्यस्यापि ज्ञाननिवर्त्यत्वं दृश्यते खलु एतेषु उदाहरणेषु। तदेव एवञ्च मिथ्यात्वं विनापि ज्ञाननिवर्त्यत्वदर्शनात् न तत् मिथ्यात्वस्य साधकम्। सम्यक्? ज्ञाननिवर्त्यत्वमस्ति इत्येतावता मिथ्यात्वं न सिद्ध्यति। कुतः? अमिथ्याभूतानामपि ज्ञाननिवर्त्यत्वं दृष्टं पूर्वोक्तेषु स्थलेषु। सम्यक्? मिथ्यात्वं विनापि यदि ज्ञाननिवर्त्यत्वमस्ति, तर्हि तद्वदेव प्रपञ्चेऽपि भवतु। ब्रह्मज्ञानेन सत्योऽपि प्रपञ्चः निवर्ततां शास्त्रप्रामाण्यात्। शास्त्रं प्रमाणमिति कृत्वा सत्यम् अपि दुरितं सेतुदर्शनेन निवर्तते।
शास्त्रं प्रमाणम् इति कृत्वा सत्यम् अपि विषं गरुडध्यानेन निवर्तते। तद्वत् शास्त्रप्रामाण्यमस्ति इति कृत्वा आत्मज्ञानेन सत्यः प्रपञ्चः निवर्तताम्। सत्यस्य प्रपञ्चस्य ज्ञाननिवर्तित्वं भवतु। कथम् इत्युक्ते शास्त्रं वदति चेत् अङ्गीकर्तुं कः क्लेशः। स्वर्गकामो यजेत इत्यत्र यागस्वर्गसाधनम् इति शास्त्रेण बोधितं। कथम् इति प्रश्नो भवति वा? शास्त्रप्रामाण्यात् तदङ्गीक्रियते। तद्वत् सत्यस्य कथं ज्ञानेन निवृत्तिः? शास्त्रप्रामाण्यात् भवतु। ज्ञानेन निवृत्तिरस्ति इत्येतावता मिथ्यात्वं स्वीकर्तव्यमिति कः आग्रहः? सम्यक् अस्ति? पश्यन्तु। एवं न न न इमानि उदाहरणानि यानि दत्तानि सन्ति तत्रापि ज्ञानस्य साक्षान्निवर्तकत्वमेव अस्ति। गरुडध्यानं साक्षात् विषं निवर्तयति। सेतुदर्शनेन साक्षात् दुरितस्य नाशो भवति। स्मरणेन संस्कारस्य साक्षान्नाशो भवति। समीचीनानि उदाहरणानि इमानि। भवन्तः किं वदन्ति? केवलं सेतुदर्शनस्थले मया सिद्धान्तस्य कश्चित् भागः उद्घाटितः, बहवः अङ्गकलापाः अपि सन्ति इति कृत्वा भवन्तः तथा वदन्ति। केवलं ज्ञानस्य साक्षान्निवर्तकत्वं तेषु स्थलेषु नास्ति इति। किन्तु सेतुदर्शनं तिष्ठतु, तद्विषये चिन्तनं कुर्मः। ज्ञानस्य स्वप्रागभावनिवर्तकत्वं तु साक्षादेव वर्तते। सेतुदर्शनस्थले अङ्गकलापः अस्ति इति अहमपि अङ्गीकरोमि। सिद्धान्तनिरूपणावसरे तद्विस्तरेण उपपादयामि च। किन्तु स्मृतेः संस्कारनाशकत्वं साक्षादेव अस्ति। अन्यस्य कस्याप्यपेक्षा नास्ति। उत्तरज्ञानस्य पूर्वज्ञाननिवर्तकत्वं साक्षादेव अस्ति। तद्वत् आत्मज्ञानस्यापि साक्षादेव प्रपञ्चनिवर्तकत्वम् अस्ति। दृष्टान्तदार्ष्टान्तिकयोः सम्यक् साम्यं तु वर्तते। केवलम् अस्माकं सिद्धान्तिनाम् इदं दायित्वं वर्तते यत् आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकमधिष्ठानप्रमात्वम् एव इति अस्माभिः इतः परं सिद्धान्तकथनावसरे साधनीयमस्ति। पूर्वपक्षिणा तु तादृशस्थलानि उक्तानि यत्र ज्ञानस्य निवर्तकत्वं रूपान्तरेण वर्तते। अस्माभिः आत्मज्ञानस्य प्रपञ्चनिवर्तकत्वम् अधिष्ठानप्रमात्वेन एव भवितुमर्हति इति साधनीयमस्ति। तदेतावता न सिद्धमस्ति। अतः इमानि उदाहरणानि साक्षात् उपकुर्वन्त्येव, पूर्वपक्षिणाम् उपकारं तु जनयन्ति एव। साक्षाज्ञाननिवर्तित्वम् एतेषां पदार्थानाम् अस्ति। भवतां प्रश्नः किमर्थम् उत्पन्नः इत्युक्ते सेतुदर्शनस्थले अन्योपि क्रियाकलापो वर्तते इति मया आदौ एव उक्तम् इति कृत्वा भवतां तथा प्रश्नः। साक्षान्नास्ति खलु अन्येपि सहकारिणः तत्र अपेक्षिताः इति। किन्तु तत् तिष्ठतु, तद् सिद्धान्तनिरूपणावसरे वक्ष्यामः। एवं किं जातं? एवञ्च मिथ्यात्वं विनापि ज्ञाननिवर्त्यत्वदर्शनात् न तत् मिथ्यात्वस्य साधकं। तत् ज्ञाननिवर्त्यत्वं मिथ्यात्वस्य साधकं न। कुतः? मिथ्यात्वं विनापि ज्ञाननिवर्त्यत्वम् अस्ति बहुत्र इति कृत्वा। सम्यक्। इदानीम् एका क्षुद्रशङ्का वर्तते। इत्युक्ते अद्वैतपक्षतः कश्चित् वक्तुं शक्नोति, वो अस्माकं मते ज्ञानप्रागभावोऽपि मिथ्या, विषमपि मिथ्या इति वक्तुं शक्नोति खलु। अस्माकं मते तथैव। ज्ञानप्रागभावः सत्यो वा? मिथ्या। विषं मिथ्या, दुरितं मिथ्या। तर्हि मिथ्याभूतस्यैव निवृत्तिं करोति इति शङ्का कर्तुं शक्यते खलु। ज्ञाननिवर्तित्वमस्ति, मिथ्यात्वं नास्ति इति त्वया कथमुच्यते? सत्यस्यैव प्रागभावस्य निवृत्तिं करोति। सत्यस्यैव संस्कारस्य स्मरणेन निवृत्तिर्भवति। सत्यस्यैव विषस्य गरुडध्यानेन निवृत्तिर्भवति इति मम पुरतः भवान् वक्तुं शक्नोति वा इति एका क्षुद्रशङ्का कर्तुं शक्यते। अवगतं वा? क्षुद्रशङ्का एव सा। यतोहि यदा इदं सर्वं क्रियते इत्युक्ते सेतुदर्शनेन दुरितं निवर्तते इति वा? सेतुदर्शनेन दुरितं निवर्तते, किन्तु मिथ्यात्वान् निवर्तते इति न खलु।
दुरितं मिथ्या इति कृत्वा सेतुदर्शनेन निवर्तते वा? दुरितं मिथ्या इति कृत्वा निवर्तेत चेत् ब्रह्मज्ञानेन एव निवर्तेत, सेतुदर्शनेन कथं निवर्तेत? सम्यक्। अतः इयं क्षुद्रशङ्का, किन्तु सा एका शङ्का मध्ये अस्ति। न्यायामृतकाराः तस्याः शङ्कायाः समाधानमपि वक्ष्यन्ति। अस्तु वा? उदाहृतेष्वपि सत्यत्व असम्प्रतिपत्त्या मिथ्यात्वमेव अस्ति इति चेत् भवता बहूनि अद्वैतपक्षतः कश्चित् शङ्कते, सिद्धान्ती न शङ्कते, अद्वैतपक्षम् अङ्गीकृत्य कश्चित् शङ्कते। का शङ्का? भोः, भवता यानि स्थलानि प्रदर्शितानि तत्र सत्यस्यैव निवृत्तिर्भवति खलु, सत्यस्यैव निवृत्तिर्भवति इति बहुवारं घोषणं करोषि, तत्र सत्यत्वं मम सम्प्रतिपन्नमेव नास्ति, तदपि सर्वं मिथ्यैव इति अहं वदामि इति आशयेन शङ्का अस्ति। उदाहृतेष्वपि सत्यत्व असम्प्रतिपत्त्या मिथ्यात्वमेव अस्ति इति चेत् अवगतम्? सत्यत्व असम्प्रतिपत्त्या, सत्यत्वम् आवयोः सम्प्रतिपन्नं नास्ति, मम मते तु तत्र मिथ्यात्वमेव वर्तते, तव मते एव सत्यत्वं वर्तते, आवयोः ऐकमत्यं नास्ति अस्मिन् स्थले। अतः सत्यस्यैव निवृत्तिर्भवति इति न वक्तव्यं, मम मते मिथ्याभूतस्यैव निवृत्तिर्भवति इति अहं वदामि। सत्यत्वं सम्प्रतिपन्नं नास्ति। सम्प्रतिपन्नम् इत्युक्ते उभाभ्याम् अङ्गीकृतं चेत् सम्प्रतिपन्नम्, अन्यथा विप्रतिपन्नम्। सत्यत्वं सम्प्रतिपन्नं नास्ति इत्याशयः। उदाहृतेष्वपि सत्यत्व असम्प्रतिपत्त्या मिथ्यात्वमेव अस्ति इति चेत् ततः परम् एका पङ्क्तिरस्ति, अस्तु वा मास्तु इति अस्ति खलु। इयं शैली सम्यक् न। प्रामादिकः पाठः सः, अस्तु इति पर्याप्तं, वा मास्तु इति कुण्डलितः पाठः। एवं केनापि उत्तरदानावसरे अस्तु वा मास्तु वा इति न उच्यते। अस्तु भवता उक्तं सम्यक् इति अर्धाङ्गीकारे अस्तु सम्यक्, भवता सम्प्रतिपत्तिर्नास्ति इति मया अङ्गीक्रियते, अस्तु तथापि इति अग्रे वक्तव्यम्। अस्तु वा मास्तु इति न। वा मास्तु इति अयमंशः कुण्डलितः, कुण्डलितः ब्राकेट् मध्ये स्थापनीयः इति। अस्तु सम्यक्, भवता सम्यक् उच्यते, भवतां मते दुरितम् अपि मिथ्या, ज्ञानप्रागभावोऽपि मिथ्या, विषं मिथ्या, स्मरणं संस्कारो मिथ्या, रागादिकं मिथ्या, सर्वं सम्यक्, किन्तु ज्ञाननिवर्त्यत्वं तस्य साधकं वा इति पृच्छामि। यतः तद् ज्ञानेन निवर्तते अतः मिथ्या इति त्वया उच्यते वा? नास्ति खलु। सेतुदर्शनेन दुरितं निवर्तते अतः दुरितं मिथ्या इति भवान् अपि न वदति खलु। सम्यक्, ज्ञाननिवर्त्यत्वात् तस्य मिथ्यात्वमिति त्वयापि न उच्यते। ब्रह्मभिन्नत्वाद्वा दृश्यत्वाद्वा अन्यत् किमपि वक्तव्यं त्वया। दुरितस्य, ज्ञानप्रागभावस्य, संस्कारस्य, रागादेः मिथ्यात्वं त्वया वक्तव्यं। ज्ञाननिवर्त्यत्वान् मिथ्या इति न उच्यते। दृश्यत्वेन हेतुना मिथ्यात्वं साध्यते, अथवा श्रुत्या उक्तमिति कृत्वा मिथ्यात्वं साध्यते। ज्ञाननिवर्त्यत्वं सेतुदर्शनेन विषं निवर्तते अतः विषं मिथ्या इति अद्वैतिना नैव उक्तं कुत्रापि। सम्यक् अवगतं वा? दुरितं मिथ्या स्यात्, किन्तु तत्र प्रमाणान्तरम् अन्वेषणीयं, ज्ञाननिवर्त्यत्वात् इति न। सम्यक्, तदेव समाधानं न्यायामृतकारैः उच्यते। भवदुक्तं सर्वं सत्यं, तव मते एतेषां मिथ्यात्वमस्ति इत्यपि सत्यं, किन्तु ज्ञाननिवर्त्यत्वं तस्य साधकं वा? न। प्रकारान्तरेण भवता तत् साध्यते इति विशेषः, न तु ज्ञानेन निवर्तते इति कृत्वा। पश्यन्तु, ज्ञानप्रागभावः ज्ञानेन निवर्तते इति कृत्वा मिथ्या इति अद्वैतिना वक्तुं शक्यते वा? न खलु। तदेव अत्र उच्यते। उदाहृतेष्वपि सत्यत्व असम्प्रतिपत्त्या मिथ्यात्वमेव अस्ति इति चेदस्तु, ज्ञाननिवर्त्यत्वमात्रं तु न तस्य साधकम् इति ब्रूमः। इदानीं न्यायामृतकाराणां पूर्वपक्षिणां तु आग्रहः तत्रैव, ज्ञाननिवर्त्यत्वमस्ति इत्येतावता मिथ्यात्वं न वक्तव्यम्। सम्यक्। अस्तु, प्रकारान्तरेण उच्यते चेत् हेत्वन्तरेण सिद्धौ च एतदुपन्यासो व्यर्थः इत्युक्ते भवान् अग्रे वदिष्यति, अस्तु तर्हि दृश्यत्वेन हेतुना तेषां मिथ्यात्वं भवतु,
अथवा नेहना नास्ति किञ्चन इति श्रुत्या तेषां मिथ्यात्वं भवतु। नाम प्रकारान्तरं भवान् प्रदर्शयति चेत् मानान्तरेण दुरितादीनां मिथ्यात्वमस्ति इति भवान् वदति चेत् ज्ञाननिवर्तित्वान्यथानुपपत्या मिथ्यात्वं सिद्ध्यति इति अयं यः उपन्यासः सः व्यर्थः। सम्यक् अस्तु, ज्ञाननिवर्त्यत्वमात्रं तु न तस्य साधकम् इति ब्रूमः। हेत्वन्तरेण सिद्धौ च एतदुपन्यासो व्यर्थः इत्युक्ते इदमर्थापत्तिप्रमाणं न वक्तव्यं। ज्ञाननिवर्त्यत्वान्यथानुपपत्या मिथ्यात्वं सिद्ध्यति इति न वक्तव्यं। हेत्वन्तरेण चेत् तदर्थम् अन्ये विचाराः सन्ति, तत्रापि न्यायामृतकारैः आक्षेपाः कृताः सन्ति एव। सम्यक्। तर्हि इदानीम् अस्माभिः ते प्रष्टव्याः, तर्हि शुक्तिरूप्यस्य कथं मिथ्यात्वं? ज्ञाननिवर्त्यत्वान् मिथ्यात्वम् इति खलु शुक्तिरूप्यस्य मिथ्यात्वं कुतः? ज्ञाननिवर्त्यत्वात्। तत्र भवता किमुच्यते इति अस्माभिः जिज्ञासया एकः प्रश्नः कर्तुं शक्यते। तत्र न्यायामृतकाराः किम् उत्तरं वदन्ति इत्युक्ते अस्माभिर्यदुक्तं तदेव वदन्ति। किं? शुक्तिज्ञानस्य रूप्यनिवर्तकत्वम् अधिष्ठानप्रमात्वेन रूपेण। तर्हि अस्माभिः उक्तः यः नियमः सः तैरङ्गीक्रियते, किन्तु आत्मज्ञानस्य प्रपञ्चनिवर्तकत्वम् अस्ति खलु, तत्र आत्मज्ञाननिवर्तकतावच्छेदकं श्रुत्या न उक्तं। तर्हि सत्यस्यापि निवृत्तिर्भवतु, मिथ्यात्वं किमर्थमिति तेषाम् आग्रहः। शुक्तिरूप्यस्थले तु अस्माभिर्यदुक्तं तत् तैरङ्गीकर्तुं शक्यते इति ते एव वदन्ति। पश्यन्तु, शुक्तिरूप्यादौ कथम् इति अस्माभिः प्रश्नः कृतः। तत्रापि ज्ञानेन निवृत्तिः वर्तते, मिथ्यात्वं च वर्तते खलु। पश्यतु, भवता एकं लिस्ट् दत्तं यत्र ज्ञानेन निवृत्तिर्वर्तते, मिथ्यात्वं तु नास्ति, किन्तु शुक्तिरूप्यमपि अस्ति खलु यत् ज्ञानेन निवर्तते मिथ्या च वर्तते। तर्हि तत्र भवान् किं वदति इति जिज्ञासया अस्माभिः प्रश्नः कर्तुं शक्यते। पश्यन्तु, शुक्तिरूप्यादौ कथम् इति चेत् शृणु, अस्माकं प्रक्रियायाः अनुवादं करिष्यन्ति। अधिष्ठानज्ञानत्वेन तत्र ज्ञानस्य निवर्तकत्वात्। तत्र शुक्तिज्ञानं रूप्यस्य निवर्तकं किं शुक्तिज्ञाननिष्ठनिवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वं, रूप्यनिष्ठनिवर्त्यतावच्छेदकम् अज्ञानकल्पितत्वरूपं मिथ्यात्वं। सम्यक्, तत्र कोऽपि क्लेशो नास्ति, तदेव वदन्ति। आचार्यः स्पष्टं न श्रुतम्। पश्यन्तु, अधिष्ठानम् इति पारिभाषिकं पदं वर्तते। भवतां प्रपञ्चस्य आधारो वर्तते न वा इति प्रश्नो वा, प्रपञ्चस्य अधिष्ठानं वर्तते न वा इति प्रश्नो वा इति तत्र तर्हि सम्यक्। तर्हि यैः प्रपञ्चस्य सत्यत्वम् अङ्गीक्रियते तैः प्रपञ्चः कुत्रापि आरोपितः इति न उच्यते खलु। तर्हि अधिष्ठानस्य अपेक्षा नास्ति, आधारः स्यात्। तेषां मते भगवान् विष्णुः यदि जगदुपादानं स्यात् तर्हि सः आधारः स्यात्, किन्तु अधिष्ठानं न। अधिष्ठानत्वम् अन्यादृशम्। अधिष्ठानत्वम् इत्युक्ते भ्रमस्थले एव। अस्माभिस्तु घटपटादीनां मिथ्यात्वं स्वीक्रियते, घटपटादिज्ञानस्य भ्रमत्वं स्वीक्रियते इति कृत्वा तत्र आत्मा चैतन्यम् अधिष्ठानमिति वक्तुं शक्यते, किन्तु अधिष्ठानमिति पदस्य आधारः इति पदस्य च समानः अर्थो नास्ति। आधारः इत्युक्ते यत्र किञ्चित् संयोगसम्बन्धेन वा समवायसम्बन्धेन वा अन्येन केनचित् सम्बन्धेन वा वर्तते, सः आधारः। अधिष्ठानं तु अन्यत्। आचार्यः किञ्चित् मन्दं वदन्तु, न अत्र एको भवति, सम्यक् न श्रूयते।
तत् तद्विषये चिन्तनीयम् अहं तद् दृष्ट्वा वदामि नाम मध्वाचार्याणां मते प्रपञ्चस्य अधिष्ठानं किम् इति तन्मतरीत्या उचितः प्रश्नो वा इति चिन्तनीयम् यतोहि अद्वैतमतम् अनुसृत्य यदा व्याख्यानं क्रियते तदानीं तु प्रपञ्चस्य अधिष्ठानं चैतन्यम् इति सम्यक् भवति प्रपञ्चस्य मिथ्यात्वात् प्रपञ्चः चैतन्ये अध्यस्तः इति अस्माभिः वक्तव्यम् अतः चैतन्यस्य अधिष्ठानत्वं सम्भवति किन्तु तन्मते यदि प्रपञ्चः सत्यः कुत्रापि न आरोपितः तर्हि तस्य सत्यस्य प्रपञ्चस्य अधिष्ठानं किञ्चिदस्ति वा इत्युक्ते तन् मयापि ज्ञात्वा एव वक्तव्यम् अहं तन्मतं तथा स्फुटं न जानामि एवम् शुक्तिरूप्यादौ कथम् इति चेत् शृणु अधिष्ठानज्ञानत्वेन तत्र ज्ञानस्य निवर्तकत्वात् सम्यक् इत्युक्ते अधिष्ठानप्रमात्वमेव ज्ञानत्वम् इत्युक्ते अधिष्ठानप्रमात्वमेव विवक्षितमस्ति अस्तु इदानीम् अधिष्ठानज्ञानत्वं नाम किम् इति अग्रे उच्यते अधिष्ठानज्ञानत्वं हि अज्ञाननाशकज्ञानत्वं सम्यक् अधिष्ठानज्ञानम् इत्युक्ते येन ज्ञानेन अज्ञानं नाश्यते येन ज्ञानेन अज्ञानस्य नाशः क्रियते तज्ज्ञानम् अधिष्ठानज्ञानम् इति स्वीक्रियताम् इदम् एकं निर्वचनम् अन्यदपि निर्वचनं तैः क्रियते अज्ञानसमानविषयकप्रमात्वं वा ज्ञानाज्ञानयोः निवर्त्य निवर्तकभावः वक्तव्यः चेत् समानविषयकत्वम् अपेक्षितम् इति दृश्यत्वहेतुनिरूपणावसरे सिद्धिकारैः विस्तरेण प्रतिपादितं वर्तते इदम् अत्यन्तं सरलया भाषया वक्तव्यं चेत् इत्थं वक्तुं शक्यते घटविषयकं ज्ञानम् उत्पन्नं चेत् घटविषयकम् अज्ञानम् एव नश्यति पटविषयकम् अज्ञानं न नश्यति सम्यक् यद्विषयकज्ञानं तद्विषयकमेव अज्ञानं नाशयति घटज्ञानेन घटाज्ञानं निवर्तते न तु पटाज्ञानं सम्यक् तर्हि अधिष्ठानज्ञानत्वं नाम किम् अज्ञानसमानविषयकप्रमात्वम् अज्ञानस्य यो विषयः स एव यस्याः प्रमायाः विषयः सा प्रमा अधिष्ठानप्रमा इति उच्यते सम्यक् अधिष्ठानज्ञानत्वं हि अज्ञाननाशकज्ञानत्वं वा अज्ञानसमानविषयकप्रमात्वं वा इति तेन रूपेण निवर्तकत्वे अधिष्ठानज्ञानत्वेन रूपेण यदा निवर्तकत्वं स्वीक्रियते तदा तन्निवर्त्यस्य तज्ज्ञानसमानविषयक अज्ञान उपादानकत्वरूपमिथ्यात्वं सिद्ध्यति इदानीं पश्यन्तु किञ्चित् मन्दं मन्दं समन्वयः कर्तव्यः रूप्यं मिथ्या इति वक्तव्यं शुक्तिज्ञानेन रूप्यं निवर्तते इति वस्तुस्थितिः शुक्तिज्ञानम् अधिष्ठानप्रमा इति वक्तव्यम् अधिष्ठानप्रमा इत्युक्ते पूर्वं किं विषयकम् अज्ञानमासीत् शुक्तिविषयकम् अज्ञानमासीत् इतोपि परिष्कृतया भाषया वक्तव्यं चेत् शुक्त्यवच्छिन्न चैतन्यविषयकम् अज्ञानमासीत् अज्ञानं चैतन्यस्यैव आवरणं करोति न तु जडपदार्थस्य इति वस्तुस्थितिः किन्तु शुक्त्यज्ञानमिति गौणः प्रयोगः क्रियते सम्यक् शुक्त्यज्ञानमासीत् तत् शुक्त्यज्ञानं रजतस्य उपादानं शुक्त्यज्ञानं रजतस्य उपादानम् इदानीं शुक्तिज्ञानम् उत्पन्नं शुक्तिज्ञानेन शुक्त्यज्ञानं निवर्तते तर्हि उपादानं निवृत्तम् उपादेयम् अनुवर्तते वा न तदपि निवर्तते तद् ह्यः उपपादितं खलु उपादाननाशेन उपादानं निवर्तते तदेव अत्रापि जातम् अधिष्ठानज्ञानेन किं कृतम् अधिष्ठानज्ञानेन शुक्तिज्ञानेन शुक्त्यज्ञानस्य निवृत्तिः कृता तर्हि शुक्त्यज्ञान उपादानकं रूप्यम् अपि निवर्तते सम्यक् स एव अर्थः अत्र विवक्षितः अस्ति तन्निवर्त्यस्य
अधिष्ठान ज्ञान निवर्त्यस्य तज्ज्ञान समान विषयक अज्ञान उपादानकत्व रूप मिथ्यात्वं सिद्ध्यति। अज्ञानोपादानकत्वम् अज्ञानकल्पितत्वम् इति अपरं मिथ्यात्वस्य निर्वचनम्। अज्ञानं यस्य उपादानं भवति तन्मिथ्या खलु। अज्ञानं यस्य उपादानं भवति तन्मिथ्या न वा। शुक्तिरूप्यं मिथ्या अज्ञान उपादानकत्वम् अस्ति इति कृत्वा खलु। अज्ञानं किं विषयकम् अधिष्ठान विषयकम्। शुक्त्यज्ञानं रजतस्य उपादानं। शुक्तिज्ञानेन शुक्तिज्ञानम् इत्युक्ते अज्ञानस्य यो विषयः ज्ञानस्यापि स एव विषयः। ज्ञानाज्ञानयोः निवर्त्य निवर्तकभावः वक्तव्यः चेत् समानविषयकत्वम् अपेक्षितं। तर्हि शुक्तिज्ञानेन शुक्त्यज्ञानं निवर्तते कुतः। द्वयोरपि विषयः शुक्तिः। सम्यक्। तर्हि उपादानं निवृत्तं चेत् उपादेयं मिथ्या इति तत्र किं वक्तव्यमस्ति पुनः। तन्निवर्त्यस्य तज्ज्ञान समान विषयक तन्निवर्त्यस्य शुक्तिज्ञान निवर्त्यस्य तज्ज्ञान शुक्तिज्ञान समान विषयक अज्ञान उपादानकत्व रूप मिथ्यात्वं सिद्ध्यति इति युक्तं शुक्त्यादि ज्ञान समान विषयक अज्ञानोपादानकत्वेन रजतादेर्मिथ्यात्वम्। सेतुदर्शनस्थले तथा नास्ति। सेत्वादि दर्शनादि निवर्त्य दुरितादेस्तु न निवर्तक ज्ञान समान विषयक अज्ञान उपादानकत्वम् इति न मिथ्यात्वम्। अस्याः पंक्तेः विस्तरेण अर्थं श्वः पुनरपि उपपादयामि। यतोहि 5 निमेषाः वा अपेक्षिताः। अत्र अस्माकं कालः समाप्तो वर्तते। यदि प्रश्नाः सन्ति तर्हि अवश्यं पृच्छन्तु। अस्याः पंक्तेः अर्थं विस्तरेण निरूप्यैव अग्रिमं विचारं प्रति गच्छामः। नाम ह्यः एव प्रथमकक्षा जाता। तत्र प्रश्नाः सन्ति वा? न भवन्तः कुत्र प्रेषितवन्तः इति मया न ज्ञातं। गूगल माध्यमेन प्रेषिताः इति खलु। हाँ, तर्हि आयोजकान् पृच्छामि अहम्। मया तु ते प्रश्नाः न लब्धाः। दृष्टान्ते साध्यं भवेत् हेतुर्भवेत् इति खलु। तत् किं प्रत्यक्षेण ज्ञातव्यम् इति वा? कस्य कस्य नम मिथ्यात्वानुमाने शुक्तिरूप्यं दृष्टान्तः। तत्र मिथ्यात्वं भवेत् दृश्यत्वम् अपि भवेत् इति खलु। किन्तु मिथ्यात्वं प्रत्यक्षेण ज्ञायते इति वक्तव्यमिति आग्रहो वा भवताम्? सम्यक् सम्यक्। नाम मिथ्यात्वं प्रत्यक्षेण ग्रहीतुं शक्यते न वा इति खलु प्रश्नः। एवं न न न इदानीं भवन्तः साक्षिभाष्यमिति वदन्ति चेत् मिथ्यात्वं प्रत्यक्षमेव खलु। प्रत्यक्षेण चक्षुषा न गृह्यते इति अन्यत्। किन्तु साक्षिभाष्यम् इत्युक्ते मिथ्यात्वविषयकं ज्ञानं प्रत्यक्षज्ञानमेव भविष्यति। अहम् इदं विचिन्त्य वदामि। मम प्रश्नः सम्यक् न श्रूयमाणः अस्ति।
हा वक्तुं शक्नुवन्ति न वयम् अत्र एकस्मिन् प्रकोष्ठे उपविष्टाः स्मः यत्र स्पीकर् बृहद् वर्तते अतः सम्यक् न श्रूयते किन्तु भवन्तः पृच्छन्तु अवगतं चेत् अहम् उत्तरं वक्तुं प्रयतिष्ये हा एवं हा सम्यक् इदानीं प्रश्नः अवगतः मया दृष्टान्तः साध्यं दृष्टान्ते साध्यं हेतुश्च प्रत्यक्षेण दृष्टान्तोऽपि तत्र दृष्टान्ते साध्यमपि हेतुरपि प्रत्यक्षेण गृहीतः भवेदेव वा इति खलु प्रश्नः तथा कोऽपि नियमो नास्ति इदानीं धर्माधर्मविषयकम् अनुमानं यदा क्रियते तदानीं कथमपि साध्यस्य प्रत्यक्षं न भवति देवदत्तः धर्मवान् सुखित्वात् इत्युक्ते मया अनुमानं क्रियते चेत् साध्यं धर्मः कथं तस्य प्रत्यक्षत्वं दृष्टान्ते साध्यम् अस्ति हेतुरस्ति इति येन केनापि प्रमाणेन ज्ञातव्यम् एतदेव व्याप्तिग्रहणं प्रत्यक्षप्रमाणेनैव कर्तव्यमिति नियमो नास्ति केवलम् अद्वैतवेदान्त इति न सर्वेषु अपि ये ये अनुमानप्रमाणम् अङ्गीकुर्वन्ति तैः सर्वैरपि व्याप्तिग्रहणं प्रमाणेन केनचित् प्रमाणेन कर्तव्यम् तावानेव तेषाम् आग्रहः प्रत्यक्षेणैव ग्राह्यम् इति आग्रहो नास्ति शब्दप्रमाणेनापि व्याप्तिः बोधयितुं शक्यते एवम् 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 हा पृच्छन्तु एवम् एवम् एवं प्रश्नः मया अवगतः ब्रह्मभिन्नत्वं तुच्छे भवितुम् अर्हति न वा इति प्रश्नः तुच्छं तु कस्यापि धर्मस्य अधिकरणं न भवति खलु तर्हि ब्रह्मभिन्नत्वं तुच्छे अतिप्रसक्तम् इति कथं वक्तुं शक्यते इति खलु प्रश्नः अहम् अस्य प्रश्नस्य श्वः समाधानं वदामि वा हा एवम् अनन्तकृष्णशास्त्रिणां सम्पादनं वर्तते खलु तत् नाम लघुचन्द्रिका सहितमेकं पुस्तकमस्ति तत् अहं फॉलो करोमि किन्तु अद्वैतसिद्धेः उत्कृष्टं पुस्तकम् इत्युक्ते बालबोधिनी टीकासहितं पुस्तकं प्रायः तद् तारा पब्लिकेशन् वाराणसी द्वारा प्रकाशितमस्ति तत्सर्वम् आर्कैव् मध्ये लभ्यते एव हा किञ्च एताः जिज्ञासाः सन्ति खलु सर्वं मेल् मध्ये प्रेषयन्तु आयोजकाः तस्य उत्तरं वक्ष्यन्ति इति एवम्
अस्तु समापयामः तर्हि। मायाकल्पितमातृता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।